देवाय नमः। प्रणम्य श्रीगणेशञ्च श्रीरामो मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालो पवननन्दनः। अञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुतिः। घ्राणो पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबलिः पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभ्यो सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। पुरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्का